त्रिपाद्वर्धुं उदयत पुरुषः पादृष्टवात् पुनः ततोऽन्ये विश्वं व्यक्रामत्शासनासने अभि ततो विराड्जायत विराजो अधिपुरुषः यस्य शक्ति त्रयेणेदं सम्प्रोक्तं सचराचरं यज्ञरूपाय तस्मै ते यज्ञसूत्रं प्रकल्पये। इदं यज्ञोपवीतं भगवते श्रीमन्नारायणाय नमः। दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ इत्यर्थं प्रतिगृह्यताम्। इदं श्रीखण्डचन्दनं भगवते श्रीमन्नारायणाय नमः। जौ 3। ओम तिला यवाः सुरश्रेष्ठ कम्बुजाश्च सुशोभना मया निवेदिता भक्त्या तान् गृहान् सुरेश्वर। एतनं रजतोपेतं नानारत्न समन्वितं भूषणार्थं च देवेश गृहान् जगतीपते। इदं भूषणार्थं द्रव्यं भगवते श्री विष्णवे नमः। पुष्पांजलि दियौं तऽ। ओम नमस्ते देव देवेश नमस्ते गरुड़ध्वज नमस्ते विष्णवे तुभ्यं व्रतस्य फलदायक एकः। पुष्पांजलि ओम भगवते श्री विष्णवे। ओम ब्रह्मेन्द्र रुद्रैरवीन्द्यमानो भवान् ऋषिर्वन्दित वन्दनीय प्राप्ता तवेयं किल कौमुदाख्या जागृश जागृश लोकनाथ। ओम मेघागता निर्मल पूर्णचन्द्रः सारध्य पुष्पाणि मनोहराणि अहं ददानीति च पुण्यहेतुः जागृश जागृश च लोकनाथ। ओम उत्तिष्ठ उत्तिष्ठ गोविन्द त्यज निद्रां जगत्पते त्वया चोद्यमाने भूत्यर्थं भुवनत्रयम्। राखू 3 बेर। ओम ब्रह्मेन्द्र रुद्रैरवीन्द्यमानो भवानि शिर्वन्दित वन्दनीयः प्राप्ता तवेयं किल कौमुदाख्या जागृश जागृश च लोकनाथ। ओम मेघागता निर्मल पूर्णचन्द्रः सारध्य पुष्पाणि मनोहराणि अहं ददानीति च पुण्यहेतुः जागृश जागृश च लोकनाथ। ओम उठाओ। ओम उत्तिष्ठ उत्तिष्ठ गोविंद त्यज निद्रां जगत्पते त्वया चोद्यमानेन उत्थितं भुवनत्रयम्। राखू। ओम ब्रह्मेन्द्र रुद्रैरवि रविवन्द्यमानो भवान् ऋषिर्वन्दित वन्दनीयः प्राप्ता तवेयं किल कौमुदाख्या जागृश जागृश लोकनाथ। ओम मेघागता निर्मल पूर्णचन्द्रः सारध्य पुष्पाणि मनोहराणि अहं ददानीति च पुण्यहेतुः जागृश जागृश लोकनाथ। ओम उत्तिष्ठ उत्तिष्ठ गोविंद त्यज निद्रां जगत्पते त्वया चोद्यमानेन उत्थितं भुवनत्रयम्। भागीरथी गंगा मनुष्य को तभी तक फल देती है जब तक कि कार्तिक मास की प्रबोधनी एकादशी नहीं आती। तीर्थ, नदी, समुद्र आदि तभी तक फल देते हैं जब तक प्रबोधनी एकादशी नहीं आती। कार्तिक मास शुक्ल पक्ष की प्रबोधनी एकादशी के व्रत का फल 1000 अश्वमेघ 100 राज सूर्य यज्ञ के फल के का हुआ पड़ता है, उसे अनेक गौदान का फल मिलता है। बोलिए श्रीमन नारायणाय नमः। कथा।